हिरण्याय च प्रवर्त्याय च नमः किंशिलाय च क्षयणाय च नमः कवर्धिने च पुनस्तये च नमो घोष्याय च गृह्याय च नमो शुष्क्याय च हरित्याय च नमो लोप्याय च लोप्याय च नमः पूर्व्याय च सूर्याय च नमः पर्ण्याय च वर्णशद्याय च नमो पौरमाणाय च निग्नदे च नमः पाखिददे च प्रखिददे च नमो वगिरिगेभ्यो देवानां हृदयेभ्यो नमो विक्षेणगेभ्यो नमो विचिन्यत्येभ्यो नमो आनिर्हदेभ्यो नमः आमीवत्येभ्यः ॐ गं गणपतये नमः। विनाशानां कर्तृभूते सनातनी गुणाश्रये गुणमयी नारायणि नमोऽस्तुते। शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशम्भभाविके देवी